नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं रत्नावली नाटिकायाः प्रश्नोत्तरस्य त्रयोदशभागस्य विषये आलोचनां कुर्मः। तर्हि आयान्तु विषयारम्भं करिष्यामः। इंद्रजाल क्रीडायाः प्रथमाविष्कर्ता कः आसीत्? इंद्रः। इंद्रजाल क्रीडा कस्मात् देवात् आगता? इंद्रदेवात्। शंबरमायासु का क्रीडा प्रतिष्ठिता आसीत्? इंद्रजाल क्रीडा। महीधरः इत्यस्य कः अर्थः? पर्वतः तथा सर्पश्च। मृगांकः कः? चंद्रः। प्रदोष इत्यस्यार्थः कः? रजनीमुखम् अथवा प्रातः कालः। इंद्रजालिकस्य गुरु को अस्ताम्? इंद्र सांबरासुरौ। गुप्तमंत्र प्रभावेण कः क्रीडां दर्शितवान्? इंद्रजालिकः। बीजनीकृतः इत्यस्यार्थः कः? जनशून्यकृतः। कांचनमाले उज्जयिनीतः आगत्य इत्यस्ति में कस्मिन् ऐन्द्रजालिके पक्षपातः इत्यत्र पक्षपात शब्दस्यार्थः कः? महान् आदरः। ब्रह्मणः आसनं किं भवति? पद्मम् अथवा पद्मासनम्। रजनीकरकलाशेखरः कः? चंद्रः। अपरपक्षे शिवः। रजनीकरः कः? चंद्रः। रजनीकरकलाशेखरे कः? धरती शिवः। दैत्यान्तकः कः? विष्णुः। विष्णोः धनुषः नाम किं? सारंगा। विष्णोः असेः इत्युक्ते खड्गस्य नाम किं? नंदकम्। विष्णोः गदायाः नाम किं? कौमुदकी। विष्णोः चक्रस्य नाम किं? सुदर्शनम् अथवा सुदर्शनः। ऐरावतः कस्य वाहनं भवति? इंद्रदेवस्य। त्रिदशः कः? देवः। त्रिदशपतिः कः? इंद्रः। विक्रमबाहोः प्रधान अमात्यः कः आसीत्? वसुभूतिः। बाभ्रव्य कस्य कंचुकी भवति? विक्रमबाहोः। वासवदत्ताय मातुलगृहं कुत्र आसीत्? उज्जयिन्याम्। वासवदत्ताय मातुलगृहात् कौ द्वौ आगच्छताम्? वसुभूति बाभ्रव्यौ। एकः पुनर्मम
खेलो अवश्यम देवेन प्रेक्षितव्यः इति कह वदति। इंद्रजालिकाः राजा उदयनाः भद्र इति कं संबोधयत् इंद्रजालिकं पारितोषिकाः इत्यस्यार्थः कः पुरस्कारः समन्तात् इत्यस्यार्थः कः चतुष्पार्श्वम् किं नाम संगीतम नृत्य गायन वाद्यम संगीतम इति उच्यते। क्षितिभृत् शब्दस्यार्थः कः राजा। जयकुंजराः इत्यस्यार्थः कः मदयुक्त हस्ती अथवा मदमत्त हस्ती। अतः उच्यते यस्य गंधम समाघ्राय न तिष्ठन्ति प्रतिद्वीपाः तम गंधहस्तिनं प्राहु नृपतेर्विजयावहम्। जरायाः सहायं मम हि परितोषोऽद्य कुरुते इति कः वदति बाभ्रव्यः। राजा विक्रमबाहु रत्नावल्याः प्रस्थान काले रत्नमालां कां प्रददौ। रत्नावलीं संवादः शब्दस्यार्थः कः सादृश्यम् अथवा तुल्यम् अथवा समानता। अभिवादन शब्दस्यार्थः कः नमस्कारः। वत्सराजः कः उदयनाः। सिंहणेश्वरः कः विक्रमबाहुः। शास्त्रम् इत्यस्यार्थः कः अश्रुमोचनम्। अलीक शब्दस्यार्थः कः मिथ्या। यानभंगात् का सागरे निमग्ना रत्नावली। कौ रत्नावलीं त्यक्तुं नौकया समुद्रे आगतवन्तौ वसुभूति बाभ्रव्यौ। निदर्शनम् इत्यस्यार्थः कः उदाहरणम् अथवा दृष्टान्तः। नौकाभंगोत्थापनकरणात् कौ जीवितौ वसुभूति बाभ्रव्यौ। भागधेयम् इत्यस्यार्थः कः भाग्यम्। आकुलः इत्यस्यार्थः कः व्यस्ताः विव्रताः व्याकुलाः। विषाद शब्दस्यार्थः कः दुःखम् अथवा खेदः। आस्यताम् इत्यस्यार्थः कः उपविश्यताम्। दुहिता शब्दस्यार्थः कः कन्या अथवा पुत्री। प्रतिवचनम् इत्यस्यार्थः कः प्रत्युत्तरम्। अन्तिकम् इत्यस्यार्थः कः तद्योगे का विभक्ति भवति। निकटम् द्वितीया विभक्ति भवति। क्रीडामहिं महिध्रः इत्यस्यार्थः कः क्रीडापर्वतः। प्लोसार्तः इत्यस्यार्थः कः दाहार्थः अथवा दाहार्तः। अद्य एतावत् पर्यन्तं त्रयोदश भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः चतुर्दश भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः
धन्यवादाः नमो नमः।